योगानन्दोपास्महे ज्ञानानन्दमयं देवं नमास्मैकाकुटुम्बाधारधरं विद्यारम्भयेन्द्रियं उपास्महे नमो गुरुभ्यः श्रीमद्भ्यः कामेभ्यो नमो नमः नमो गुरुभ्यः सर्वेभ्यः श्रीशादिभ्यो नमो नमः नमो विकरते तस्मै नारायणो भवे येन श्रुति समालोच्य सूत्रं हरिमरङ्कृतं महारत्नसुवत्रणं भावमय प्रज्वलन्तविग्रहणं वेदाद्रीशपदार्थकं पितमकं वेदान्तं शोधम् कालामन्त्ररहस्य कोविदवर्णारायणोपासकं योगानन्दपदार्थदेशिकमहं योगीन्द्रवर्यं वदे मन्त्रराज परमार्थवेदिनं मामनुपरवर्यवासिनं ममकादिनासिकं भज योगानन्दपरमङ्गलं विशतेऽस्य निकटे अन्तरशास्त्रार्थपाठकं समहं शिरसा वन्दे पद्मनाभकृन्तदा औके सुले जातं वेङ्कटार्पितवासनं भारतीयसगोत्रसम्भूतं श्रीनिवासगुरुं भजे निरुपमवनसिन्धु नित्यलक्ष्मी समेतो निकरणनिगममे ज्योतिष्ठिमे वेङ्कटेशः यचरणसमर्थासक्तभक्तवरक्षी वसतु हृदये मे स्वाङ्ग्रे भक्तिं विदन्मन्नु विशुद्धविज्ञानगणस्वरूपं विज्ञानविष्णारणवत्तदीक्षं दयानिदं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये ओङ्कारलक्षितमहोमयसन्नखांसुं नक्षत्रपूजितसहस्रधलाग्रयुग्मं मोदावहादिकमठायितपुल्पदेशं लक्ष्मीहयानमहं चरणं प्रपद्ये विद्यामूर्तिमखण्डचन्द्रवलयश्वेतारविन्दस्थितं हृद्यापस्फटिकाद्यनिर्मलधनं विद्योतमानं श्रिया वामाङ्गस्थितपल्लवां प्रचलसत्याख्यान्तमाम्नायवागर्दान् आदिमपूरुषं हयमुखं ध्यायामि हंसात्मकम् ओम वेदराजेन्द्रहांगेन्द्राय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्कर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षिताय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः गौरवसुभद्रस्य गोपालाशरणतिष्ठन्तो खतुमिसाचाः येते बालकाः येते क्षामविरोधेन ब्रह्मक्रमसमानवे एतो भूवः ॐ महः उज्जयः उन्नवः ॐ सत्यं मोदत्सवितुर्वरेण्यं भगो देवस्य देवः द्यो यो नः प्रचोदयात् सोमापोज्योतिरसमृतं ब्रह्मोर्वस्त्रं श्रीभगवताग्नेया भगवद्गीतां शिवे सोमने द्वितीयमुहूर्ते श्रीमहाविष्णुराग्नेया वृत्तवानस्याद्य ब्रह्मणः द्वितीयवराहे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चान्द्रवर्णिन श्रीप्लवनामसंवत्सरे शुभपक्षे शुभद्र शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषप्रतिष्ठायामस्य शुभगुरुनिर्माणस्य शिवक्षस्य गोपालाशरणस्य मुख्यवतीराज्यस्य जानवीराज्यस्य धारवीराज्यस्य सहकुटुम्बानां गौतमसुभद्रस्य हरिनामाशरणस्य लक्ष्मीनरसिंहराज्यस्य सहकुटुम्बानां गौतमसुभद्रस्य कृष्णमाशरणस्य सूर्यमणिराज्यस्य ऐश्वर्यराज्यस्य हेमन्तराज्यस्य सहकुटुम्बानां ब्रह्मसुभद्रस्य अमरदीपराज्यस्य कल्याणीराज्यस्य अक्षतालक्ष्मीराज्यस्य ऋतिकाराज्यस्य सहकुटुम्बानां सनातनगोत्रस्य अशोकचार्यराज्यस्य लक्ष्मीबाईराज्यस्य संतोषकुमारराज्यस्य अवज्योतिराज्यस्य सहकुटुम्बानां उपनिरगोत्रस्य अशोक्यधराज्यस्य रूपालीराज्यस्य कौशिकराज्यस्य तुरायादराज्यस्य सहकुटुम्बानां सनातनगोत्रस्य अशोकचार्यराज्यस्य लक्ष्मीबाईराज्यस्य संतोषकुमारराज्यस्य नवज्योतिराज्यस्य कार्तिकेयराज्यस्य भानुप्रियाराज्यस्य स्वातिराज्यस्य सहकुटुम्बानां
समन्वयसुगोत्रस्य चन्द्रमूर्तिनन्दस्य वैशालीनं सहकुटुम्बानां बालकुलगोत्रस्य वेङ्कटरमणरेड्डस्य श्रीदेवीनन्दस्य साई मनस्विनन्दस्य साई मनोहरनं सहकुटुम्बानां चिरशैलगोत्रस्य नारायणनन्दस्य अन्नपूर्णानन्दस्य विजयसाईनन्दस्य कृष्णसाईनन्दस्य सहकुटुम्बानां बालकुलगोत्रस्य कृष्णरेड्डस्य कुमारानन्दस्य साई प्रीतमरेड्डस्य सहकुटुम्बानां विघ्नोलगोत्रस्य शरच्चन्द्रारेड्डस्य सुप्रियानन्दस्य विवेकानन्दस्य भगवान् रेड्डस्य शोभानन्दस्य सहकुटुम्बानां पृथ्वीवरगोत्रस्य हर्षवर्धन रेड्डस्य मनीषानन्दस्य सहकुटुम्बानां नरसिंहरेड्डस्य इंदुमतिनन्दस्य सहकुटुम्बानां सांख्यायनगोत्रस्य श्रीशरणन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य मनोषानन्दस्य अधिकानन्दस्य श्रीनाथनन्दस्य नवन्तिनन्दस्य सहस्रन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य मुकेशश्रीनन्दस्य सोनीनन्दस्य विकासनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां चतुर्गोत्रस्य महिमानन्दस्य मंजुनानन्दस्य यशवन्तरेड्डस्य कवितानन्दस्य सहकुटुम्बानां नवरसेनगोत्रस्य मनोचार्यनन्दस्य सुजातानन्दस्य कृष्णानन्दस्य नन्दस्य रामेन्द्रगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां अगौरसेवत्रस्य वंशीकृष्णानन्दस्य हिमजानन्दस्य सहकुटुम्बानां वैकृतिमहर्षवर्गस्य विजयकुमारानन्दस्य अजयनन्दस्य विष्णुमल्लिकार्जुनसुरेनं सहकुटुम्बानां शैलगोत्रस्य विकासनन्दस्य पावननन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानन्दस्य सहकुटुम्बानां नक्षत्रगोत्रस्य भानुशङ्करनन्दस्य विद्यानन्दस्य रविहानन्दस्य ईशानन्दस्य सहकुटुम्बानां गोलबालगोत्रस्य मल्लेशनन्दस्य नागमणिनन्दस्य परमेश्वरनन्दस्य साहित्यानन्दस्य मदनं सहकुटुम्बानां कल्लगोत्रस्य नागमित्रसुजयनन्दस्य मोनिकानन्दस्य ज्ञानचैतन्यानन्दस्य वेङ्कटरमणनन्दस्य श्रावणं सहकुटुम्बानां नगरगोत्रस्य नरेशनन्दस्य नागराणीनन्दस्य महेश्वरनन्दस्य अनन्मानं सहकुटुम्बानां ऐडपालगोत्रस्य पांगुरानन्दस्य शिवकुमारीनन्दस्य कृष्णकरनन्दस्य विनयकार्तिकनन्दस्य दीप्तिवन्द्रनन्दस्य क्रियानन्दस्य रोहितानन्दस्य सहकुटुम्बानां मसनगोत्रस्य सत्यनारायणनन्दस्य चन्द्रकलानन्दस्य नवीनकुमारनन्दस्य सुनीतानन्दस्य हर्षन् लक्ष्मीनन्दस्य सहकुटुम्बानां यादवगोत्रस्य मोहन रेड्डीनन्दस्य वारीनन्दस्य शशिकेशनन्दस्य सहकुटुम्बानां चन्द्रगोत्रस्य वेणुगोपालरेड्डस्य उमादेवीनन्दस्य हर्षवर्धनरेड्डस्य हरिवर्धनरेड्डस्य सहकुटुम्बानां कर्पूरेलगोत्रस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौर्यतेजनन्दस्य सुब्बारावनन्दस्य वेङ्कटरमणनन्दस्य सहकुटुम्बानां भारद्वाजगोत्रस्य अनिलानन्दस्य शेषवनन्दस्य वेङ्कटश्रीकान्तनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य अनितानन्दस्य श्रीधरगौडनन्दस्य यतीशगौडनन्दस्य विजयलतानन्दस्य आदित्यगौडनन्दस्य प्रतिकानन्दस्य विजयकुमारगौडनन्दस्य वन्दिकानन्दस्य सहकुटुम्बानां मणिरामनन्दस्य शेषवनन्दस्य वेङ्कटश्रीकान्तस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य अनितानन्दस्य शशिधरगौडनन्दस्य सतीशचरितानन्दस्य आदित्यगौडनन्दस्य प्रतिकानन्दस्य विजयकुमारगौडनन्दस्य वन्दिकानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य
राधिकानन्दस्य सौम्यानन्दस्य विजय सायगौडनन्दस्य साव्यानं सह कुटुम्बानं पुण्यगोत्रस्य नागभूषणगौडनन्दस्य स्वरूपिणनन्दस्य साहित्यजगौडनन्दस्य सङ्गीतानं सह कुटुम्बं जगतामणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य अरुणानन्दस्य फल्गुणं सह कुटुम्बानं रामानुजगोत्रस्य अन्यनन्दस्य श्रावणनन्दस्य श्रेयांसानन्दस्य सह कुटुम्बानं आस्पदब्रह्मणस्वर्गस्य नागराजुनन्दस्य श्रीलतानन्दस्य शिवकुमारनन्दस्य शिवकुमारनन्दस्य आकाङ्क्षानं सह कुटुम्बानं रविकरगोत्रस्य चन्द्रमौळिनन्दस्य बहुलादेवीनन्दस्य पृथ्वीनन्दस्य नन्दस्य सुष्मानं च निर्वेदं सह कुटुम्बानं नागस्य गोत्रस्य शान्तिस्वरूप पात्रानन्दस्य प्रवालिनन्दस्य अयानन्दस्य सह कुटुम्बानं मिथुनकुलगोत्रस्य ईश्वरानन्दस्य सत्यवतीनन्दस्य लोकेशानन्दस्य नन्दितानन्दस्य गुरुचरणनन्दस्य मिहिरानन्दस्य किशोरनन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निखितानन्दस्य गान्धीनन्दस्य नीतुनिधिश्रीनन्दः श्रीश्रीनन्दः मातृगोत्रस्य सूर्यनारायणमूर्तिनन्दस्य करुणश्रीनन्दः कौण्डिन्यगोत्रस्य कनकराजुनन्दस्य सीतानन्दस्य ऋतुगन्धायक्षितानन्दः उपनीलगोत्रस्य शिवशङ्कर नटिनं द्वेषणतायिष्टानन्दस्य अग्रणन्दः गोत्रस्य मोहनकुमारनन्दस्य पद्मावती किरणं सागुणं कुटुम्बानं वसिष्ठमहर्षिगोत्रस्य किरणकुमारनन्दस्य प्रियङ्कानन्दस्य दीक्षितानन्दस्य जयरामगुणं कुटुम्बानं दक्षिणमहाबलिगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भारतेजनन्दस्य मीरानन्दस्य गौतमनन्दः कुटुम्बानं मार्कण्डेयगोत्रस्य सुरम् अच्युतरावनन्दस्य सुवर्णनन्दस्य संहितानन्दस्य चरितानन्दस्य सह कुटुम्बानं वार्धरसुगोत्रस्य रामशिवदीपकनन्दस्य शैलजानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य कपादेवनन्दः कुटुम्बानं वसिष्ठमहासुगोत्रस्य आयुर्वेशनन्दस्य श्रावणनन्दस्य श्रीहानन्दस्य सह कुटुम्बानं मार्कण्डेयस्य राममोहननन्दस्य रेणुकानन्दस्य साईदीक्षानन्दस्य सह कुटुम्बानं छन्नफलगोत्रस्य संतोषकुमारनन्दस्य रजितानन्दस्य वेङ्कटरमणं सह कुटुम्बानं गौतमसुगोत्रस्य भट्टाभिरामाचार्यनन्दस्य माधवेन सह कुटुम्बानं आर्गवतगोत्रस्य रविचन्द्रानन्दस्य रामानीनं सह कुटुम्बानं आत्रेयसुगोत्रस्य एयनन्दस्य लक्ष्मीविजयानन्दस्य लक्ष्मीदक्षिणं सह कुटुम्बानं तिरुवरुगोत्रस्य रवीन्द्रनाथरेड्डनन्दस्य सुभाषरेड्डनन्दस्य निहारिकारेड्डनन्दस्य कार्तिकारेड्डनन्दस्य रामसुब्बारेड्डनन्दस्य नागलक्ष्मणं सह कुटुम्बानं कसबरिगोत्रस्य अनूजनन्दस्य अभिषानन्दः कुटुम्बानं कसबरिगोत्रस्य प्रवीणकुमारनन्दस्य कुमारानन्दस्य ऋत्विकनन्दस्य मानदेवनन्दः कुटुम्बानं केम्बेडगोत्रस्य सरोजिनीमानन्दस्य भाग्यानन्दस्य श्रीनिवासानन्दस्य कवितानन्दस्य सिद्धार्थानन्दः सहस्रानन्दः कुटुम्बानं गौरवगोत्रस्य इंदिराबाईनन्दस्य मोहन शिवकुमारनन्दस्य श्रुतिनन्दस्य अभिषेकनन्दः कुटुम्बानं पुलिगोत्रस्य राजेन्द्रनन्दस्य निर्मलनिदेशं नृदेशं सह कुटुम्बानं पुरसालगोत्रस्य
अभिषेकनन्दस्य रेणुकानन्दस्य अदित्रिनन्दस्य रियाक्षं सहकुटुम्बानं भारतगोत्रस्य अत्तुषानन्दस्य कुमारनन्दस्य विनायकं सहकुटुम्बानं मार्कण्डेयगोत्रस्य श्रीकान्तनन्दस्य महेश्वरीनन्दस्य नक्षत्रं महाराष्ट्रं सहकुटुम्बानं चोरोलगोत्रस्य विश्वनाथ प्रताप यादवनन्दस्य सुरनन्दं श्रेयांश यादवनन्दस्य नितीश यादवनन्दं सहकुटुम्बानं पद्मरेड्डिगोत्रस्य अशोककुमार शारदानन्दस्य हरीशनन्दस्य विक्टोरियानन्दस्य दीनानन्दस्य स्मितानन्दं सहकुटुम्बानं पाटवलगोत्रस्य बालकृष्णानन्दस्य मंजुलानन्दस्य नीरदानन्दं वेयशयनं देवाशं सहकुटुम्बानं वडगणेशगोत्रस्य सत्यवती देवीनन्दस्य मणिकुमारनन्दस्य श्रीवाणीनन्दस्य निष्कानन्दस्य अर्जुननन्दस्य पार्थसारथनन्दस्य रम्यस्वातिनन्दस्य श्रीरामनन्दं सहकुटुम्बानं सुवर्णगोत्रस्य दयानन्द यादवनन्दस्य वनलक्ष्मीनन्दस्य वारी सनन्दानन्दस्य नागराज यादवनन्दस्य सहकुटुम्बानं पुरवालगोत्रस्य Nandisya, Indonandisya, Nishtanandisya, Agudumanan, Karamagotrasya, Saikiranandisya, Pratibhanan, Sanmukanandan, Sahakudumanan, Bhusalagotrasya, Narasimhanandisya, Vijay Lakshminandisya, Chandrasekharanandisya, Lakanand, Sahakudumanan, Bhusalagotrasya, Geetasrinandisya, Rajanandisya, Chandrahasrinandisya, Punarrayanand, Sahakudumanan, Bharatvajigotrasya, Ratanbata, Chandrahasrinandisya, नंदिस्य संजयाराणी नंदिस्य ऐश्वर्यानंदिस्य हर्षितानंदिस्य कार्तिकेयानंदन जयकुमार जगन्नाथस्य शंकरनंदिस्य शंकररावनंदिस्य शोभाराणीनंदिस्य शिवकुमारनंदिस्य राधिकानंदिस्य गायत्रीनंदिस्य महेशनंदिस्य श्रीयानंद जयकुमारं कौमुदीगोत्रस्य जयरामगौडनंदिस्य राणीनंदिस्य अरुणकुमारनंदिस्य निकितानंदिस्य हर्षवर्धन जयकुमार चंद्रबालगोत्रस्य हरेक प्रसाद रेड्डी ज्योति जितेंद्र प्रसाद रेड्डी मेरे प्रसाद रेड्डी अवगुणमानं भद्रगोत्रस्य जयकुमार नंदिस्य राधादेवी नंदिस्य रुद्र नंदिस्य आर्यनंद अवगुणमानं कौलिगोत्रस्य वासुकोनंदिस्य काव्यानंदिस्य प्रणवी नंदिस्य यशस्वी अवगुणमानं रक्तगोत्रस्य हनुमंतरावनंदिस्य लक्ष्मीनंदिस्य पार्थानंदिस्य स्वातिनंदिस्य ऋषिनंदिस्य आदित्यानंद अवगुणमानं राजगोत्रस्य रघुचारिनंदिस्य लावण्यनंदिस्य दीपकनंदिस्य पवननंदिस्य चंद्रोचारिनंदिस्य सहकुटुम्बानं श्राद्धगोत्रस्य लोकाश्रीनंदिस्य अरुणनंदिस्य वेंकटानंद देवमानं सहकुटुम्बानं गुरुगोत्रस्य कोटेश्वर रामनंदिस्य तेजकुमारिनंदिस्य वेंकट साईनंदिस्य सच्चिदानंद सहकुटुम्बानं गादियगोत्रस्य संजयानंद रविनंद भास्करनंद सहकुटुम्बानं पालकयगोत्रस्य सोमय्यानंदिस्य रूपादेवी नंदिस्य शरणिनंद नितीश नीलेशनं सहकुटुम्बानं गोत्रस्य साईकिरणनंदिस्य हेमलतानंदिस्य शैलजानंद वर्धनंद सहकुटुम्बानं मुद्रपालगोत्रस्य सुधाकरनंदिस्य सरोजनंदिस्य वंशीकृष्णनंदिस्य हरिदिव्यानंदिस्य कलादेवीनंदिस्य अजीवकानंदिस्य सहकुटुम्बानं टंकुटूरुगोत्रस्य अरुणकुमारिनंदिस्य सुष्मानंदिस्य अलीहानंदिस्य मदन मोहन रेड्डिनंदिस्य गोलक्ष्मीदेवीनंद सहकुटुम्बानं कौंडिन्यगोत्रस्य धनचक्रगौडनंदिस्य राजेश्वरीनंदिस्य हर्षवर्धनगौडनंदिस्य सहकुटुम्बानं रामगोत्रस्य सिद्धार्थनंदिस्य प्रियदर्शनंदिस्य शोभानंद सहकुटुम्बानं मुंद्रोडगोत्रस्य राम गोपालरेड्डनंदिस्य श्रावणीनंदिस्य
वाणीश्रीनन्दस्य विनीतं प्रतिशतं सह कुटुम्बानां मनोरवत्रस्य अच्युतनन्दस्य पद्मनन्दस्य राजेशरेड्डी अमृतानन्द सह कुटुम्बानां वरिष्ठवत्रस्य विश्वनाथ रवीन्द्रनन्दस्य निर्माण चलियत्वं सह कुटुम्बानां भारतवत्रस्य मधुनारायण विक्रानन्द सह कुटुम्बानां कस्तूरस्य रमादेवनं मनोदनं सूर्यराजं सह कुटुम्बानां आनन्दवद्रस्य श्रीहरिहर भास्कर पल्लंप्राज शर्मानन्दस्य मीनाक्षी देवीनन्दस्य तेजस्विनं सह कुटुम्बानां टङ्गुटोलवत्रस्य सन्तोषरेड्डिनन्दस्य हर्षनन्दस्य अंजनीरेड्डिनन्दस्य प्रचेतरेड्डिनं सह कुटुम्बानां कौडजिवत्रस्य वसन्तगौडनन्दस्य साहित्यजीनन्दस्य दीपान्वनन्दस्य दकीर्तन सावित्रिनं सह कुटुम्बानां मुरुगालवत्रस्य ीनाफ्रीमण्डेन चैतन्य महाराष्ट्र निर्माणं सह कुटुम्बानां सौभद्रस्य चन्द्रकुमारस्य चन्दानं सूर्यकुमारनन्दस्य कार्तिकेयनं सह कुटुम्बानां नागेन्द्र महेश्वरस्य रञ्जितकुमारनन्दस्य मनीषं देवकनन्दस्य धीरनन्दस्य ध्रुवनन्दस्य कुटुम्बानां सह कुटुम्बानां गौतमसुभद्रस्य परिकुमारनन्दस्य सौजन्यनन्दस्य वेङ्कटनाथवेङ्कटेश्वर वेङ्कटनाथवेङ्कटेश्वर सह कुटुम्बानां सूर्यकुलवर्धस्य राजेन्द्रनन्दस्य सुरेखनन्दस्य शिवरामकृष्णप्रसन्नन्दस्य बालाजीप्रसादकलावतिनं सह कुटुम्बानां धनञ्जयपुत्रस्य वीरवेङ्कटसत्यनारायणवर्मनन्दस्य वाणिनन्दस्य सृजनवर्मानन्दस्य लक्ष्मीसुधिनन्दस्य कृषिनं सह कुटुम्बानां वसिष्ठवत्रस्य वेङ्कटसोमराजुनन्दस्य शिल्पानन्दजीवनवर्धनं सह कुटुम्बानां श्रीवत्सवत्रस्य जगन्मोहनरावनन्दस्य भावननं साईमानसनन्दस्य भारतनं सह कुटुम्बानां श्रीवत्सवत्रस्य जगन्मोहनरावनन्दस्य भावननं साईमानसनन्दस्य भारतनं भारतीयं सह कुटुम्बानां राजनन्दवत्रस्य श्रीकल्याणनन्दस्य सुधाराणीनन्दस्य श्रीवैष्णवीनं सह कुटुम्बानां वेणुनन्दवत्रस्य लक्ष्मीरेड्डिनन्दस्य पावनीनन्दस्य टीनारेड्डन्दस्य रियान्सरेड्डं सह कुटुम्बानां इधरवत्रस्य राकेशनन्दस्य सह कुटुम्बानां कोणालवत्रस्य दुर्गाप्रसादनन्दस्य सुभलक्ष्मणन्दस्य यशवन्तवेङ्कटसाई कुमारनन्दस्य शारिका गौरीप्रियनं सह कुटुम्बानां सुवर्णसिंहवत्रस्य अग्निमित्रनन्दस्य श्रुतिनन्दस्य हर्षं ज्ञानेश्वर नृत्यमाणनं सह कुटुम्बानां पाकिवत्रस्य अरुणकुमारनन्दस्य सत्यस्वतन्त्रजीक्षणस्य वाञ्छिकनं चन्द्रकलानं सह कुटुम्बानां चिरकुलवत्रस्य पाकिवत्रस्य अरुणकुमारनन्दस्य बबीधनं गुणार्जनं प्रमाणनं सह कुटुम्बानां चिरकुलवत्रस्य मोहनरेड्डिनन्दस्य सीतानन्दस्य श्रीनवनीतनन्दस्य श्रीलक्ष्मणनन्दस्य राजारेड्डं सह कुटुम्बानां कवणरवत्रस्य अजयगौडनन्दस्य मर्गमानं साईरामगौडस्य रसनं सह कुटुम्बानां श्रीधरवत्रस्य वेङ्कटगुरुचरण कार्तिकनन्दस्य मधुरिमानन्दस्य महालक्ष्मी साई पृथ्वीनन्दस्य श्रीनिवासरावनन्दस्य सत्यवतीनं सह कुटुम्बानां आपरवेणुवत्रस्य राजेयनन्दस्य अजम्मानन्दस्य कृष्णानन्दस्य गङ्गामृणं श्रीकान्तनन्दस्य वरुणज्योत्सनं सह कुटुम्बानां पचिकानुवत्रस्य राधाकृष्णत्व ममतानं दीपकनन्दस्य वैशालं वेङ्कटरं नीरणं सह कुटुम्बानां बसवरेड्डिवत्रस्य
च ममतानन्दिस्य स्नेहानन्दिस्य मुकुन्दानन्दस्य अनुराधानं सहकुटुम्बानं कौण्डिन्यवत्रस्य श्रीनिवासराजनन्दस्य कृष्णकुमारनन्दस्य ऋषिकेशनन्दस्य श्रीलक्ष्मीनन्दस्य नवीनन्दस्य आदिग्निजनं सहकुटुम्बानं केशवभद्रस्य चन्द्रशेखरनन्दस्य माधुरीनन्दस्य साईकृष्णरेड्डस्य वज्रम्मानं सहकुटुम्बानं भारतीगलभद्रस्य पुल्लयनन्दस्य हेमलतनन्दस्य सिद्धार्थ सैचन्द्रनन्दस्य भार्गवनन्दस्य चारुभाषणजनं सहकुटुम्बानं भार्गवनन्दस्य चारुभाषणनन्दस्य सूर्यतेजानन्दस्य सहकुटुम्बानं कौण्डिन्यवत्रस्य श्रीधरकौण्डन्यस्य रचितानन्दस्य हर्षवर्धनन्दस्य परिणयनं सहकुटुम्बानं वीरशतभद्रस्य प्रभाकररेड्डन्यस्य मानेश्वरनन्दस्य नागेश्वरेड्डं सहकुटुम्बानं कौण्डिन्यवत्रस्य रचनानन्दस्य वितरणस्य लक्ष्मीवर्धनस्य गीतानन्दस्य वेदानन्दस्य आराध्यानं सहकुटुम्बानं मुनिवल्लभद्रस्य दुर्लभवेङ्कटेश्वरनन्दस्य वेङ्कटरत्नं रमेश्वर सहकुटुम्बानं सदाशिवभद्रस्य श्रीनिवासनन्दस्य पूर्णिमानन्दस्य राहुल रमेश्वरन सहकुटुम्बानं मत्स्यभद्रस्य वेङ्कटेश्वरनन्दस्य लक्ष्मीनन्दस्य वेङ्कटसाहित्यनं सहकुटुम्बानं राहुलभद्रस्य विजयकुमारनन्दस्य नागलक्ष्मण संतोषकुमारनन्दस्य सानुषानं सानिनं सेवनं साईकरणं राजेश्वरनं सहकुटुम्बानं गुण्टकुलभद्रस्य गुण्टकुलभद्रस्य नागराजनन्दस्य कृष्णवेणस्य विजयधरं अक्षितं रमणाम्बनं सहकुटुम्बानं गिरिराजनभद्रस्य श्रीनिवासरावनन्दस्य धनलक्ष्मणनन्दस्य नित्यानन्दस्य पार्थसारथिनन्दस्य सहकुटुम्बानं कौण्डिन्यवत्रस्य सुनीलनन्दस्य श्रीकारानन्दस्य धीरानन्दं सञ्जनानं सहकुटुम्बानं प्रकरणस्य विजयगोपालनन्दस्य लक्ष्मीकुमारं शरत्चन्द्रानन्दस्य लास्यानन्दस्य सिद्धार्थजयचन्द्रनं सहकुटुम्बानं जोगेश्वरभद्रस्य नागभूषणस्य हरितनन्दस्य वीरेन्द्रनन्दस्य सुमनश्रीनन्दस्य आश्रितनन्दस्य हरेशनन्दस्य अद्यानन्दस्य अयान्षं सहकुटुम्बानं योगभद्रस्य कुमारबाबुनन्दस्य प्रशान्तिनन्दस्य यजुर्वेदकुमारनन्दस्य वेङ्कटरमणं सहकुटुम्ब संगमपुत्रस्य मधुसूदनानन्दस्य पद्मानन्दस्य हरिप्रसादनन्दस्य मञ्जुलं गगनानन्दस्य चन्द्रप्रकाशं देवसुमनेन्द्र देवीशनं सहकुटुम्बानं बैडपालभद्रस्य अमरेन्द्ररेड्डस्य निकरेड्डस्य वसुमतीनन्दस्य विजयभास्कररेड्डस्य हरिप्रियं रङ्गिरेड्डं मधुरेड्डं सहकुटुम्बानं यशट्लगोत्रस्य किरणकुमारनन्दस्य माधवीनन्दस्य चिन्मयायतनन्दस्य निकुञ्जं सुभद्रनं सहकुटुम्बानं भास्करगोत्रस्य निकुञ्जनन्दस्य लावण्यसुजनं मणिहासं चन्द्रेश्वरगोत्रस्य विवेकानन्दस्य श्रीनाथनं विक्रान्तनन्दस्य मध्वनन्दस्य मनस्य मनुष्यकं सहकुटुम्बानं वेदालगोत्रस्य मारणं धर्मं धनाडिगोत्रस्य शेखरं शरणं दीक्षणं सहकुटुम्बानं कपिला महर्षिपुत्रस्य राजेश्वरनन्दस्य पुष्पानन्दस्य अभिषेक शरतिप्रियानं सहकुटुम्बानं मातृयशभद्रस्य वेङ्कटगोपाल कृष्णमूर्तिसत्यपालनस्य वेङ्कटसूर्य अच्युतरामसुब्बारावनन्दस्य लीला हरिप्रियानन्दस्य सहकुटुम्बानं मार्कण्डेयपुत्रस्य श्रीनिवासनन्दस्य बालचरणलक्ष्मीकान्तं सहकुटुम्बानं लक्ष्मीनन्दस्य साईनाथनन्दस्य माधवेनं सहकुटुम्बानं धर्मेन्द्रेण शोभानं अचित्रं राधिकानं सहकुटुम्बानं मैडिपालभद्रस्य वरसाईकृष्णानन्दस्य वेङ्कटरमणानन्दस्य दुर्गालक्ष्मण मणिकण्ठन नागलक्ष्मण सहकुटुम्बानं मार्कण्डेयपुत्रस्य श्रीनिवासनन्दस्य माधवेनं लक्ष्मीकान्तं ऋतिकानं सहकुटुम्बानं बालकृष्णस्य अमृतकृष्णं ललितानं सहकुटुम्बानं काशपद्मस्य पट्टाभिरामानन्दस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य लक्ष्मीनन्दस्य आदित्यानन्दं सहकुटुम्बानं रेशन्नभद्रस्य अरसय्यानन्दस्य ललितानन्दस्य वरुणकुमारनं तरुणं च मन्द्रानं सहकुटुम्बानं विनागुणभद्रस्य श्रीनिवासनन्दस्य दिव्यानन्दस्य वरुणतेजनं सहकुटुम्बानं चण्डीश्वरभद्रस्य अश्वत्थानन्दस्य प्रेमानन्दं राहुल नागेशनन्दस्य
शाबरानंदस्य निर्मलकुमार दिवाकर मणितन जयकुमार बसवेश्वर गोत्रस्य रमेश कुमार नंदस्य सुवर्ण कार्तिक नंद जयकुमार ब्रह्मदेवस्य कृष्णनंदस्य निर्मल शिवानी नंद जयकुमार आत्मेय गोत्रस्य आदित्यानंदस्य निहारिकानंदस्य सहकुमार देवल गोत्रस्य श्रीधर नंदस्य कसरलक्ष्मणंदस्य कौशलनंदस्य जयशंकर जयकुमार चोरुंड गोत्रस्य महेंद्र यादवनंदस्य कुमारानंदस्य स्नेहानंदस्य साईशरणनंदस्य अनुष्ठानंदस्य मल्लिकार्जुननंदस्य वर्धनंद जयकुमार कौशिकनंदस्य आलोककुमारनंदस्य संगीतकुमारनंदस्य कुमारीनंदस्य प्रियांशुन जयकुमार देवचवंदस्य सूर्यकुमारनंदस्य उषानंदस्य महेंद्र संदीपनंद जयकुमार सदानंदस्य बालयनंदस्य जनाबाबुनंदस्य आनंदनंदस्य सौजन्यनंदस्य अनुश्रीलक्ष्मणनंदस्य मौलिका श्रीलक्ष्मणन जयकुमार वेदरसोदरस्य रामकृष्णनंदस्य सीतालक्ष्मणनंदस्य श्रीलक्ष्मीनंदस्य अन्नपूर्णानंद जयकुमार आर्यकुमार गोत्रस्य वेंकटस्वामीनंदस्य पद्मावतीनंदस्य नित्यश्रीनंदस्य साहित्य पुण्यमणि जयकुमार अनन्तलक्ष्मणस्य रतननंदस्य राजेश्वरीनंदस्य सहकुटुम्बः अक्षन्तरगोत्रस्य नरसिंहरावनंदस्य स्वप्नानंदस्य लक्ष्मीकान्तनंदस्य हेमन्तनंदस्य लक्ष्मीनाथ साईशारदनं सहकुटुम्बः वेंडिरेकुलगोत्रस्य वेंकटरेड्डिनंदस्य श्रीदेवीनंदस्य मन्वितनं सहकुटुम्बः रेचन्दगोत्रस्य राघवेश्वररावनंदस्य रमादेवीनंदस्य रविकृष्णनंदस्य जयादेवीनंदस्य धन्वनायक साई श्रीनंदस्य सहकुटुम्बः वेंबडिचक्रगोत्रस्य वेणुमाधवनंदस्य मोहिनी शांतिनंदस्य नित्यसाई श्रीनंदस्य नेत्रसाई श्रीनंदस्य सहकुटुम्बः अंतर्गोत्रस्य श्रीनिवासनंदस्य मंजुनानंदस्य साई कृष्णानंदस्य अखिलानंद सहकुटुम्बः दशवर्षस्य निखिलनंदस्य अभिषानंद सहकुटुम्बः बालकुलगोत्रस्य महेंद्र रेड्डनंदस्य गीतानंदस्य श्रीकृष्णन सहकुटुम्बः चंडोजगोत्रस्य रविनंदस्य राधिकानंदस्य अविनाशानंदस्य वीरस्वामीनंदस्य लक्ष्मीनंद सहकुटुम्बः शिवगोत्रस्य शंकरराजनंदस्य शैलजानंदस्य ओंकारनंदस्य शिवानंद सहकुटुम्बः वैगलगोत्रस्य वेंकटनारायण सतीशवचनंद यतिराज श्रीनिवासनंदस्य मोहिनीनंद सहकुटुम्बः महिपालगोत्रस्य कोटवीर वेंकट सत्यनारायणनंदस्य श्रीलक्ष्मीनंदस्य साई दुर्गा प्रसादनंदस्य वेंकट तेजानंदस्य सहकुटुम्बः नागेश्वरगोत्रस्य श्रीनिवासनंदस्य स्वातिराणीनंदस्य इशिकानंदस्य हर्षिकानंद सहकुटुम्बः सत्यप्रतिपदस्य बालुप्रकाशानंदस्य नागरेखानंदस्य योगाश्वरनंदस्य पांडुनंदस्य भाग्यमान सहकुटुम्बः नक्षत्रगोत्रस्य भिक्षपतिन सत्यमान श्यामकुमार साईकुमार स्वातिनंद सहकुटुम्बः गार्गीगोत्रस्य श्रीनिवासनंदस्य वसंतानंद विहितानंद एतंजानंद सहकुटुम्बः ग्रहपरगोत्रस्य साईनुनंदस्य लक्ष्मीनाथ हेमंत प्रसादनंदस्य रंजन साईकृतन संगीतानंद सहकुटुम्बः गोत्रस्य पारिजातनंदस्य वेंकटेश्वरनंदस्य मंजुलानंदस्य लक्ष्मी प्रसन्नानंद सहकुटुम्बः वसुमलगोत्रस्य स्वप्नानंदस्य नागचंद्रनंदस्य नितिनंद सहकुटुम्बः कौलिगोत्रस्य वेंकटकृष्णमणिनंदस्य अंजलि विजयकुसुमकुमारनंदस्य विष्णुतेज कार्तिकनंदस्य सहकुटुम्बः कौलिगोत्रस्य प्रदीपनंदस्य पद्मावतीनंदस्य वासंतिन बालमहेश्वर सहकुटुम्बः श्री भगवता ज्ञेय भगवत्री चरितम् कालसंध्यान्तरे देवी कोशमदेवता पूजा अंचकलिश्य ओम ध्यानं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये देवी नारायण नमस्ते श्रीमात्रे नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नगजपतिमहागणान् अक्षतानि समर्पयामि राजयोः पाद्यं समर्पयामि अर्थयोः अर्घ्यं समर्पयामि मुखे आचरणं समर्पयामि सिद्धोदकस्नानं वस्त्राणं पुष्पाणि समर्पयामि यज्ञोपवेदं परमं पवित्रं प्रजापतेभ्यः सहजं पुरस्तादु आयुष्यमग्रियं प्रतिपञ्चशुभ्रं यज्ञो वेदं परमस्य यज्ञोपवेदानं पुष्पं समर्पयामि अलङ्करणार्थं पुष्पं श्रेष्ठ दिव्यपुष्पा दिवासिता भूता ब्रह्मपवित्रेण पूता सूर्यस्य रश्मिभिः दिवात्रिणमः नानाविध परिमलपत्रपुष्पं पूजां करिष्ये ॐ ॐ ॐ प्रकृत्यै नमः विकृत्यै नमः विद्याय नमः श्रद्धाय नमः विभूत्यै नमः
श्रव्ये नमः परमात्म्याय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः सुजये नमः स्वाहाय नमः तथाय नमः सुधाय नमः संज्ञाय नमः हिरण्मयाय नमः लक्ष्म्ये नमः नित्यपुष्टाय नमः वावर्णे नमः अनवृत्ये नमः नित्ये नमः दीप्त्याय नमः वसुधाय नमः वसुधारण्ये नमः कमलाय नमः कान्ताय नमः कामलाक्षय नमः क्रोधसम्भवाय नमः अनुग्रहदाय नमः दये नमः अनघाय नमः अशोकाय नमः हिरण्याय नमः हरिवल्लभाय नमः अमृताय नमः वेद्याय नमः कृष्णये नमः दारिद्र्यनाशने नमः ऋतुपुष्करण्ये नमः शान्ताय नमः शुक्लमार्गम्बराय नमः ये नमः भास्कर्ये नमः निर्मल्याय नमः परारोहाय नमः अस्मिन्ये नमः वसुन्धराय नमः उदाराङ्गाय नमः हरिण्ये नमः देवमालिन्ये नमः अनधान्यगत्ये नमः जये नमः तेजसौम्याय नमः उपमेश्वरानन्दाय नमः लक्ष्मे नमः वसुप्रदाय नमः हिरण्यप्राकाराय नमः समुद्रतनयाय नमः प्रियाय नमः मंगलादेव्यै नमः विष्णुपक्षस्थलस्थिताय नमः नारायणसमाश्रिताय नमः दारिद्र्यसंसन्ये नमः सर्वोपद्रववारिण्ये नमः नवदुर्गाय नमः महाकाल्यै नमः ब्रह्मविष्णुवाच्यवाय नमः विकालज्ञानसम्पन्नाय नमः गणेशये नमः श्रीमात्रे नमः नानाविध अयमापत्रपुष्पपूजां समर्पयामि राजाधिराजाय कृष्णाय नाहिने नमो वयं वै श्रवणाय कुर्महे समें गावां कामकामाय वश्यं कामेश्वर वै सर्वलोकदातुः कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः ॐ तत्सरति भूतेषु गुहायां विश्वं सर्वं यज्ञस्वं
षट्कारः स्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः वन्दताप आपो ज्योतिरसंवतं ब्रह्म भूर्भुवः सर्वं वीराणः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो वेदोक्तसमर्मदिव्य मन्त्रपुष्पं समर्पयामि प्रदक्षिणं ज्ञानिकान् च पापानि जन्मान्तर्दानि जातानि तानि रक्षन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवात् त्राहि मां कृपया देव शरणागतवत्सल अन्यदा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष श्री आवहिदेवता प्रदक्षिणनमस्कार साष्टाङ्गनमस्कार अपराधनमस्कार पूजानमप्य मतहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मया षोडशब्दपूजां समर्पयामि